सांख्ये योगवित्तमः श्री भगवान वाचा मय्या वेषमदयेव नित्ययुक्ता उपासते श्रद्धया परया उपेता नेमे युक्ता तमामताः एतत्सर्वमनित्येषम् अव्यक्तं पयुवाचते सैवत्लकमचिन्तं च कूटस्थमचनं ध्रुवं सन्नियमेन्द्रियग्रामं सैवत्लसमबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिदुक्तम् इह व्यक्ति यवाप्यते एतत्सर्वाणि कर्माणि मयि सन्निधत्ताः अनेनैव योगिना मां ध्यायन्त उपासते तेषामहं स्मृत्वा मत्स्यसंसारसागरे भवामि न चिरां पार्थ मय्या वेशितचेतसा मय्येव मनः आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अतो ऊर्ध्वं न संशयः अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छातु धनञ्जयः।